ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाच्यै नमः ॐ पद्मालयाय नमः ॐ पद्मायै नमः ॐ शुच्यै नमः ॐ स्वाहाय नमः ॐ स्वधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मयै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ अतिथ्यै नमः ॐ दित्यय नमः ॐ दीप्तायै नमः ॐ वसुधाय नमः ॐ वसुधारिण्यै नमः ॐ कमलाय नमः ॐ कान्तायै नमः ॐ कामाक्ष्यै नमः ॐ क्रोधसम्भवाय नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्ध्यै नमः ॐ अनघाय नमः ॐ हरिवल्लभायै नमः ॐ अशोकाय नमः ॐ अमृतायै अमृताय नमः ॐ दीप्ताय नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्ष्यै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियाय नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धाय नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यय नमः ॐ य नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहदर्यै नमः ॐ चतुर्भुजायै नमः ஓம் சந்திரூபாய நமராய நம ஓம் இலா நம ஆன நம புஷியை நம சிவாய நம சிவகத்தியை நம சத்ய நம ஓம் விமலா நம ஓம் விஷய நம ॐ पुष्ट्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्ताय नमः ॐ शुक्लमाल्याम्भराय नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयाय नमः ॐ वरोरुहाय नमः ॐ यशस्विन्यै नमः ॐ वसुन्धराय नमः ॐ बुदारङ्गाय नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्त्र्यय नमः ॐ सिद्ध्ये नमः ॐ त्रेण सौम्याय नमः ॐ शुभप्रदायै नमः ॐ ॐपावेश्मगतानन्दाय नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ रमायै नमः ॐ मङ्गलादेव्यय नमः ॐ विष्णुवक्षस्थलस्थिताय नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रिताय नमः ॐ दिद्र्यध्वंसिन्य नमः ॐ देव्यै नमः ॐ सर्वोपध्रववारिण्यय नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यय नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यय नमः ॐ श्रीवरमहालक्ष्मीदेव्यै नमः